प्रवेशपुस्तके दशमपाठे सम्बोधनम् इति विभक्तिः दर्शिता अस्ति। सम्बोधनं किमर्थम्? एवं वयम् आह्वयितुम् इच्छामः तदा सम्बोधनविभक्तिः भवति। प्रथमा विभक्ति सदृशी सम्बोधनविभक्तिः अस्ति। अत्र हे इति शब्दः, भोः इति शब्दः संस्कृतेन तत्र भवति। यथा हे बालक, हे बालकौ, हे बालकाः, हे देव, हे देवौ, हे देवाः। एवं पुल्लिङ्गे। स्त्रीलिङ्गे हे बालिके, हे बालिके, हे बालिकाः। एवं नपुंसकलिङ्गे हे मित्र, हे मित्रे, हे मित्राणि। एवं सम्बोधनानि भवन्ति। यथा वयं भगवद्गीतां पठामः, तत्र श्रीकृष्णः कौन्तेय, पार्थ एवं संबोधयति, अर्जुनं संबोधयति, तत्र संबोधन विभक्तिः भवति। भारत एवं तत्र संबोधनं भवति। पुनः एतेषां विभक्तीनाम् उपयोगः अस्ति। प्रश्नवाचक अव्ययानि यदा सन्ति, उदाहरणार्थं किमर्थम् इति प्रश्नः अस्ति, उत्तरस्य शब्दः चतुर्थी विभक्ति मध्ये भवति, अथवा अर्थम् इति शब्दं योजयित्वा तत्र चतुर्थी तत्पुरुष समासः भवति। बालकः किमर्थं विद्यालयं गच्छति? बालकः पठनाय, चतुर्थी विभक्तिः, विद्यालयं गच्छति अथवा पठनार्थं विद्यालयं गच्छति। एवं चतुर्थी विभक्तिः। किमर्थम् इति प्रश्नः अस्ति, तस्य उत्तरं चतुर्थी विभक्ति मध्ये अस्ति। कुत्र इति प्रश्नः अस्ति, तस्य उत्तरं सप्तमी विभक्ति मध्ये भवति। दिनेशः कुत्र निवसति? दिनेशः चिपळूणे निवसति। किन्तु यदा गतिवाचक क्रियापदम् अस्ति तदा कुत्र प्रश्नस्य उत्तरं द्वितीया विभक्ति मध्ये भवति। दिनेशः कुत्र गच्छति? दिनेशः महाविद्यालयं गच्छति, द्वितीया विभक्तिः। कुतः इति प्रश्नः अस्ति, कोठून् इति। कुत्र, कोठे, किमर्थं, कशासाठी। एवं प्रश्नवाचक अव्ययानि सन्ति। कुतः आगच्छति? सावित्री कुतः आगतवती? सावित्री कुन्दापुरतः आगतवती। एवं अत्र तः इति प्रत्ययः भवति, अथवा पंचमी विभक्तिः भवति। सावित्री कुन्दापुरात् आगतवती। एवं कुतः इति प्रश्नस्य उत्तरं पंचमी विभक्तिः भवति। अनन्तरं कदा इति प्रश्नः। उत्तरमस्ति समयवाचकशब्दः, दिनवाचकशब्दः, मासवाचकशब्दः, वर्षवाचकशब्दः अस्ति, तस्य सप्तमी विभक्तिः भवति। उदाहरणार्थं रामनवमी कदा अस्ति? बुधवासरे अस्ति, 17 दिनाङ्के अस्ति, एप्रिल् मासे अस्ति, अस्मिन् वर्षे अस्ति। एवं उत्तराणि सन्ति। कदा इति प्रश्नस्य उत्तरं सप्तमी विभक्ति मध्ये भवति। एवं सप्त ककाराः सन्ति, सप्त प्रश्नाः सन्ति। प्रश्नवाचक विशेषणम् अस्ति, सर्वनाम अस्ति, अथवा अव्ययम् अस्ति। सर्वनाम अस्ति अथवा अव्ययम् अस्ति, विशेषणं न। तर्हि तत्र किम् इति प्रश्नः अस्ति? पुल्लिङ्गे कः, स्त्रीलिङ्गे का, नपुंसकलिङ्गे किम् इति प्रश्नः अस्ति। तदा उत्तरं प्रथमा विभक्ति मध्ये भवति। उदाहरणार्थं सचिनः कः अस्ति? सचिनः क्रीडकः अस्ति। फूलदेशपाण्डे महोदयः कः अस्ति? फूलदेशपाण्डे महोदयः लेखकः अस्ति। प्रथमा विभक्तिः, क्रीडकः, लेखकः, अध्यक्षः। अनन्तरं कुत्र इति प्रश्नः अस्ति।
सप्तमी विभक्ति मध्ये उत्तरं स्थलवाचक शब्दस्य सप्तमी, किन्तु गतिवाचक क्रियापदम् अस्ति तदा द्वितीया विभक्तिः भवति। कुत्र गच्छति, महाविद्यालयं गच्छति। कुत्र निवसति, चिपूर्णे निवसति। सप्तमी तथा गतिवाचकम् अस्ति चेत् द्वितीया। कति इति प्रश्नः, तस्य उत्तरं संख्या अस्ति। उदाहरणार्थं सप्ताहे कति वासराः सन्ति, सप्ताहे सप्तवासराः सन्ति। वर्षे कति मासाः सन्ति, वर्षे 12 मासाः सन्ति। कदा इति प्रश्नः, उत्तरं सप्तमी मध्ये समयवाचकं सप्तमी मध्ये भवति। उदाहरणार्थं गणेशोत्सवः भाद्रपदमासे अस्ति। गणेशोत्सवः कदा अस्ति, भाद्रपदमासे। एवं सप्तमी विभक्तिः भवति। कुतः इति प्रश्नः अस्ति। पञ्चमी विभक्ति मध्ये उत्तरम् अस्ति अथवा तः प्रत्ययः भवति। अहं चिपूर्णतः मुम्बईं गच्छामि, अहं चिपूर्णात् मुम्बईं गच्छामि। एवं कथम् इति प्रश्नः अस्ति, उत्तरं तृतीया विभक्ति। अहं कथं वदामि, अहं संस्कृतेन वदामि। एवं तृतीया विभक्तिः भवति। किमर्थं चतुर्थी विभक्ति भवति। अहं पठनाय ग्रन्थालयं गच्छामि, अहं पठनार्थं ग्रन्थालयं गच्छामि इति। अत्र कापि समस्या अस्ति वा, कृपया वदन्तु। न भगिनि, हा, तत्र चतुर्थी विभक्त्यायाः स्लैड् मध्ये हा, नगराय गच्छति वाक्यमस्ति। हा, कुत्र अस्ति तथा गतिवाचक्रियापद असल्यास द्वितीया आम्, एवं अस्ति न, नगराय गच्छति किमर्थम्? हा, तदपि भवितुमर्हति। यदा साहित्ये पठामः खलु, साहित्ये पठामः तदा तत्र कदाचित् एवं भवति इति ज्ञानार्थं तत्र लिखितमस्ति। किन्तु वयं व्यवहारे द्वितीया विभक्तिः एव तत्र भवति। कदाचित् सप्तमी अपि भवति वा? गति ग्रामे गच्छति, न वने न गतिवाचकमस्ति क्रियापदं, तर्हि द्वितीया विभक्तिः एव भवति। एव अस्ति। हा, तत्र यत्र सप्तमी विभक्ति प्रयोगः अस्ति न, तत्र कदाचित् अस्ति इति क्रियापदम् अध्याहृतम् अस्ति, कदाचित् एवं भवति। अस्तु, अहं धन्यवादः। महाविद्यालये इत्युक्ते अहं महाविद्यालये अस्मि। शिक्षकः, हा, शिक्षकः केन्द्रे अस्ति इति। शिक्षकः केन्द्रे अस्ति, शिक्षकः केन्द्रं गच्छति। यदा क्रियापदं गतिवाचकमस्ति तदा द्वितीया विभक्तिः भवति। धन्यवादः। हा। एवं अष्टविभक्तीनां दर्शनं प्रवेशपुस्तके एकादशे पाठे अत्र विभक्तिः अस्ति, अनन्तरं तस्य कारकविभक्तिः अस्ति, पुनः प्रश्नवाचक सर्वनाम अथवा अव्ययं किमस्ति तदपि लिखितमस्ति, पुनः अर्थः कः इति लिखितमस्ति। एवं तालिका मध्ये अष्टविभक्तयः एकत्र। उदाहरणार्थं संबोधन विभक्तिः, प्रथमा विभक्तिः कथमस्ति, सदृशम्, एवं तत्र अस्ति। तत्र प्रश्नः, कर्तृपदं
प्रथमा विभक्तिः अस्ति, कर्ता अस्ति वाक्ये, कः, का, किम् इति प्रश्नः अस्ति। पुल्लिङ्गे कः, स्त्रीलिङ्गे का, नपुंसकलिङ्गे किम् एवं। यः क्रियां करोति सः कर्ता, प्रथमा विभक्तिः। द्वितीया विभक्तिः अस्ति, कर्म पदम् अस्ति। तर्हि प्रश्नः कं, कां, किम् इति प्रश्नवाचक सर्वनाम। ईप्सितं यदस्ति तत् द्वितीया विभक्ति मध्ये कर्मपदस्य द्वितीया। तृतीया विभक्तिः अस्ति करणं, करणस्य तृतीया, साधनं, क्रियायाः साधनं। कथं करोति, केन साधनेन एवं तत्र प्रश्नः भवति। चतुर्थी विभक्तिः सम्प्रदानस्य, कस्य कृते, कस्मै ददाति, कस्यै ददाति एवं। किमर्थं करोति, क्रियां करोति, किमर्थम्, अहं संस्कृतं वदामि, किमर्थम्, आनन्दार्थम्, अहम् आनन्दप्राप्त्यर्थं संस्कृतं पठामि, संस्कृतं वदामि, किमर्थम् इति प्रश्नस्य उत्तरं चतुर्थी विभक्ति मध्ये अस्ति। पुनः पंचमी अस्ति अपादानम्, इत्युक्ते कुतः दूरं गच्छति, तस्मात्, तस्याः वा दूरं गच्छति, तस्य पंचमी विभक्तिः भवति। अहं गृहतः महाविद्यालयं गच्छामि, अहं गृहात् महाविद्यालयं गच्छामि। अनन्तरं षष्ठी विभक्ति कारक विभक्तिः नास्ति, षष्ठी सम्बन्धदर्शक विभक्तिः अस्ति। यस्य सम्बन्धः अस्ति तस्य षष्ठी विभक्तिः भवति। कस्य, कस्याः इति प्रश्नवाचक सर्वनाम भवति। कस्य मन्दिरम् अयोध्यायाम् अस्ति, अयोध्यायां श्रीरामस्य मन्दिरम् अस्ति, श्रीरामस्य षष्ठी विभक्तिः अस्ति। कस्याः मन्दिरं कोल्हापुरे अस्ति, महालक्ष्म्याः मन्दिरं, महादेवी, महादेव्याः मन्दिरं कोल्हापुरे अस्ति एवं। षष्ठी विभक्तिः सम्बन्धवाचकम् अस्ति। सप्तमी विभक्तिः अधिकरणस्य, स्थानस्य, स्थलस्य, आधारस्य। सप्तमी विभक्तिः आधारः स्थलस्य अस्ति तथा समयस्य अस्ति। समयवाचक सप्तमी, स्थलवाचक सप्तमी। प्रश्नाः सन्ति, कस्मिन् मासे दीपावली अस्ति एवं प्रश्नाः सन्ति। पुनः कार्यालयः कस्मिन् नगरे अस्ति एवं प्रश्नाः सन्ति। कस्मिन्, कस्यां, कस्यां नगर्यां विधानभवनम् अस्ति एवं प्रश्नाः सन्ति। अतः अधिकरणस्य सप्तमी विभक्ति, मुम्बै नगरे विधानसभा अस्ति, रत्नागिर्याम् आम्रफलानि सन्ति एवं सप्तमी विभक्ति मध्ये उत्तराणि सन्ति। एवं विभक्तीनाम् अभ्यासः प्रवेशपुस्तके अस्ति। इदानीं क्रियापदानां पुनस्मरणं कुर्मः। प्रवेशपुस्तके प्रथमपाठे प्रथमा विभक्तिः कर्तृपदं, पुल्लिङ्गे बालकः, बालकौ, बालकाः, स्त्रीलिङ्गे बालिका, बालिके, बालिकाः, नपुंसकलिङ्गे फलं, फले, फलानि एवं शब्दाः सन्ति। इदानीं क्रियापदस्य अभ्यासः। लट् लकारः इत्युक्ते वर्तमानकालः। एते सर्वे शब्दाः वाक्ये प्रथमपुरुषः इति शब्देन निर्दिश्यन्ते। यतः यः वदति सः स्वस्य विषये वदति तर्हि उत्तमपुरुषः, यम् उद्दिश्य वदति तस्य विषये वाक्ये वर्णनम् अस्ति चेत् मध्यमपुरुषः, अन्यस्य विषये वदति चेत् प्रथमपुरुषः। अतः अत्र बालकः हसति इति प्रथमपुरुषे एकवचनं, बालकौ हसतः
प्रथमपुरुषे द्विवचनं, बालकाः हसन्ति इति प्रथमपुरुषे बहुवचनम्। एतानि क्रियापदानि सन्ति। क्रियापदानां पुरुषभेदः अस्ति, वचनभेदः च अस्ति, लिङ्गभेदः नास्ति। अतः बालिका हसति, बालिके हसतः, बालिकाः हसन्ति, मित्रं हसति, मित्रे हसतः, मित्राणि हसन्ति। एवं वाक्यानि सन्ति यत्र क्रियापदानां लिङ्गभेदः नास्ति। पुनः अत्र प्रश्नवाचकाः अपि सन्ति। अनन्तरं मध्यमपुरुषः उत्तमपुरुषः च। उत्तमपुरुषे अस्मत्सर्वनाम् अहम् आवां वयं, मध्यमपुरुषे युष्मत्सर्वनां त्वं युवां यूयम् इति प्रथमा विभक्तिः कर्तृपदम्। अतः वाक्यानि भवन्ति त्वं हससि, युवां हसतः, यूयं हसथ। उत्तमपुरुषे अहं हसामि, आवां हसावः, वयं हसामः। इदानीम् एषा रचना अस्ति, लट् लकारः अस्ति वर्तमानकालः, यत्र प्रथमपुरुषे कः हसति, कौ हसतः, के हसन्ति, मध्यमपुरुषे त्वं हससि, युवां हसतः, यूयं हसथ, उत्तमपुरुषे अहं हसामि, आवां हसावः, वयं हसामः इति 9 वाक्यानि सन्ति। एषा तालिका लट् लकारस्य वर्तमानकालस्य तालिका। पुनः अत्र व्यवहारे पुरुषः अस्ति चेत् भवान् हसति, भवन्तौ हसतः, भवन्तः हसन्ति। महिला अस्ति चेत् भवती हसति, भवत्यौ हसतः, भवत्यः हसन्ति इति व्यवहारे स्मर्तव्यम्। पुनः लट् लकारस्य स्त्रीलिङ्ग पुल्लिङ्ग नपुंसकलिङ्ग वाक्यानि प्रथमपुरुषस्य कृतानि चेत् एवं मिलित्वा 15 वाक्यानि भवन्ति। एषा तालिका लट् लकारस्य परस्मैपदस्य तालिका। क्रियापदानां प्रकारद्वयमस्ति, परस्मैपदम्, आत्मनेपदं च। एषा तालिका परस्मैपदस्य लट् लकारस्य वर्तमानकालस्य तालिका अस्ति। एतादृशी तालिका पुनः आत्मनेपदस्य वर्तमानकालस्य तालिका। बालकः वन्दते, बालकौ वन्देते, बालकाः वन्दन्ते, त्वं वन्दसे, युवां वन्देथे, यूयं वन्दध्वे, अहं वन्दे, आवां वन्दावहे, वयं वन्दामहे। एवं तालिका अस्ति। एवं किं क्रियापदं परस्मैपदी क्रियापदम् अस्ति, किं च आत्मनेपदी क्रियापदम् अस्ति इति स्मरणं करणीयम्। एतत् आवश्यकम्। यथा वयं कस्यचित् जनस्य परिचयं सम्यक् स्मरामः, एषः कुत्र निवसति, किं कार्यं करोति इति सर्वं वयं तस्य वैशिष्ट्यं किं, तस्य कः गुणः इति कथं वयं स्मरामः, सः कुत्र निवसति इति वयं कथं स्मरामः, तथा क्रियापदस्य अपि स्मरणम् आवश्यकम्। परस्मैपदी क्रियापदमस्ति वा आत्मनेपदी क्रियापदमस्ति इति वयं तस्य क्रियापदस्य परिचयं मनसि स्थापयामः, स्मरणं कुर्मः। अत्र कापि शङ्का अस्ति वा? भगिनी वदामि वा? उद्दिश्य किम् अस्ति? परस्मैपदी आत्मनेपदी कापि उद्दिश्यः अस्ति वा? तत्र पूर्वं तत्र नाम कथमस्ति पश्यन्तु। परस्मैपदं तथा आत्मनेपदं। या क्रिया अस्ति आत्मनः कृते भवति आत्मनेपदं, या क्रिया परस्य कृते अपि भवति परस्मैपदम्। एवं तत्र पूर्वं भेदः भवेत् इति एकः सिद्धान्तः अस्ति, एकः एवं सिद्धान्तः। किन्तु अनन्तरं किं भवति,
तत्र मूलं किम् इत्यस्य विस्मरणं भवति। वयम् अधुना किं स्मरामः, केवलं भेदः अस्ति इत्येव स्मरामः वयम्। धन्यवादः। अधुना अस्मिन् अस्मिन् वाक्यप्रयोगे कः अंशः महत्वपूर्णः इति पश्यामः। अस्यां वाक्यरचनायां कर्तरिप्रयोगः कर्तृवाच्यः प्रयोगः अस्ति। इत्युक्ते किम्? अत्र रचना महत्वपूर्णा। अत्र कर्तृपदस्य प्रथमा अस्ति, कर्मपदस्य द्वितीया विभक्तिः अस्ति। क्रियापदस्य रचना कथं भवति? कर्तृपदस्य कः पुरुषः, किं च वचनं, तदनुसारं क्रियापदं भवति। इत्युक्ते क्रियापदस्य परिवर्तनं कदा भवति? यदा कर्तृपदस्य पुरुषपरिवर्तनं भवति, वचनपरिवर्तनं वा भवति, तदा क्रियापदस्य परिवर्तनं भवति। एवं एषा वाक्यरचना अस्ति कर्तृवाच्यः प्रयोगः इति। कर्तरि प्रयोगः। अत्र कर्तृपदं प्रधानं, कर्तृपदं महत्वपूर्णं, कर्ता महत्वपूर्णः, अतः कर्तरि प्रयोगः। यः महत्वपूर्णः तस्य प्रथमा विभक्तिः महत्वं दर्शयति। अधुना यथा लट् लकारस्य वर्तमानकालस्य तालिका आसीत्, तथा इदानीं प्रवेशपुस्तके चतुर्थपाठे लङ् लकारस्य इत्युक्ते भूतकालस्य तालिका अस्ति। भूतकालस्य किं वैशिष्ट्यं? भूतकालस्य क्रियापदं यत्र भवति तत्र पूर्वम् अयोजितः भवति। अत्र कथमस्ति वाक्यं? बालकः अगच्छत्, बालकौ अगच्छताम्, बालकाः अगच्छन्। त्वम् अगच्छः, युवाम् अगच्छतम्, यूयम् अगच्छत। उत्तमपुरुषे अहम् अगच्छम्, आवाम् अगच्छाव, वयम् अगच्छाम इति परस्मैपदी क्रियापदम्। आत्मनेपदी क्रियापदेषु एकं पश्यामः। बालकः अवन्दत, बालकौ अवन्देताम्, बालकाः अवन्दन्त, त्वम् अवन्दथाः, युवाम् अवन्देथाम्, यूयम् अवन्दध्वम्। उत्तमपुरुषे अहम् अवन्दे, आवाम् अवन्दामहि, वयम् अवन्दामहि। एवम् आत्मनेपदस्य तालिका अस्ति। इदानीं व्यवहारे यत्र लङ् लकारस्य प्रयोगः अस्ति, तस्मिन् स्थाने लट् लकारस्य क्रियापदम् अपि भवितुम् अर्हति। तस्य अग्रे स्म इति अव्ययं भवति। स्म इति अव्ययं भूतकालं दर्शयति। अतः वर्तमानकालस्य क्रियापदस्य अग्रे स्म इत्यस्य प्रयोगः भवति चेत् भूतकालस्य अर्थः भवति। एवं सुलभता भवति। उदाहरणार्थं गोपालः करोति स्म, गोपालः अकरोत्। अहं वदामि स्म, अहम् अवदम्। एवं यत्किमपि वाक्यं वर्तमानकालस्य क्रियापदम् अस्ति, अग्रे स्म लिखामः, तर्हि भूतकालस्य अर्थः भवति। एवं वयम् अत्र वाक्यपरिवर्तनं कर्तुं शक्नुमः। प्रवेशपुस्तके पञ्चमपाठे स्म इति अव्ययं दर्शितम् अस्ति। पुनः अग्रे वाक्यानि सन्ति, वयं परिवर्तनस्य अभ्यासं कर्तुं शक्नुमः। एवं यदि लङ् लकारे वाक्यम् अस्ति, तस्य लट् लकारः अग्रे स्म इति अव्ययम्। गायिका राष्ट्रम् अवन्दन्त, क्षम्यतां, गायिका राष्ट्रम् अवन्दत एकवचने। गायिका
राष्ट्रं वन्दते स्म। पुनः गायिका गायिकाः राष्ट्रम् अवन्दन्त, बहुवचने अस्ति। गायिकाः राष्ट्रं वन्दन्ते स्म। एवं परिवर्तनं कर्तुं शक्नुमः। प्रेरणार्थः इति प्रवेशपुस्तके पञ्चमपाठे लकारः। पश्यन्तु, वर्तमानकालः, भूतकालः, भविष्यत्कालः इति कालत्रयम् अस्ति। पुनः क्रियापदस्य अर्थः भवति। तत्र कालः न अपेक्षितः, केवलम् अर्थः अपेक्षितः। उदाहरणार्थं प्रेरणार्थः, आज्ञार्थः। अत्र लोट् लकारः इति व्याकरणे तस्य संज्ञा अस्ति, लोट् लकारः। अत्र आज्ञा अस्ति, आज्ञार्थः। वाक्यानि कथं भवन्ति? परस्मैपदी क्रियापदम्। बालकः गच्छतु, बालकौ गच्छतां, बालकाः गच्छन्तु, त्वं गच्छ, युवां गच्छतं, यूयं गच्छत, अहं गच्छामि, आवां गच्छाव, वयं गच्छाम। अधुना उत्तमपुरुषे वाक्यानि कथं भवन्ति? यतः अहं स्वस्य कृते आज्ञां ददामि वा? अहं स्वस्य कृते आज्ञां ददामि वा? न। तर्हि अहं कस्यचित् अनुमतिं प्रष्टुम् उत्तमपुरुषे लोट् लकारस्य प्रयोगं करोमि। उदाहरणार्थं यदि अत्र अहं अन्तः आगन्तुम् इच्छामि, तर्हि अहं पृच्छामि, अहं प्रविशामि किम्? मी आत येऊ का? अहं प्रविशामि किम्? एवम् अनुमतिं स्वीकर्तुम् उत्तमपुरुषे आज्ञार्थस्य उपयोगः भवति। पुनः आत्मनेपदी क्रियापदम्। बालकः वन्दतां, बालकौ वन्देतां, बालकाः वन्दन्तां, त्वं वन्दस्व, युवां वन्देथां, यूयं वन्दध्वम्, अहं वन्दै, आवां वन्दावहै, वयं वन्दामहे इति पञ्चमपाठे लोट् लकारः दर्शितः। भविष्यत्कालः लुट् लकारः प्रवेशपुस्तके षष्ठे पाठे। इदानीम् अत्र किञ्चित् समानता अस्ति। किं? लट् लकारस्य प्रत्ययाः, लुट् लकारस्य प्रत्ययाः, लट् लकारस्य वर्तमानकालस्य, लुट् लकारस्य भविष्यत्कालस्य प्रत्ययाः समानाः। मध्ये स्य इति एकम् अक्षरम् आगच्छति, स्य इति अक्षरम्। अतः एतस्य नाम स्य भविष्यत्कालः इति अपि अस्ति। एवं वाक्यानि कथं भवन्ति? बालकः गमिष्यति, बालकौ गमिष्यतः, बालकाः गमिष्यन्ति, त्वं गमिष्यसि, युवां गमिष्यतः, यूयं गमिष्यथ, अहं गमिष्यामि, आवां गमिष्यावः, वयं गमिष्यामः इति परस्मैपदी क्रियापदम्। आत्मनेपदी क्रियापदम्। बालकः वन्दिष्यते, बालकौ वन्दिष्येते, बालकाः वन्दिष्यन्ते, त्वं वन्दिष्यसे, युवां वन्दिष्येथे, यूयं वन्दिष्यद्वे, अहं वन्दिष्ये, आवां वन्दिष्यावहे, वयं वन्दिष्यामहि इति आत्मनेपदी लुट् लकारः। इदानीम् एषः कर्तृवाच्यः प्रयोगः, कर्तरिप्रयोगः अस्ति, यत्र क्रियापदस्य स्थाने वयं क्रियापदस्य स्थाने कृदन्तस्य उपयोगं कर्तुं शक्नुमः। कृदन्तम् इति किं? धातुः अस्ति, तस्य अग्रे प्रत्ययः भवति, तेन विशेषणस्य निर्माणं भवति। क्रियापदस्य निर्माणम् अस्ति चेत् लकारः भवति। क्रियापदस्य निर्माणम् अत्र नास्ति, अत्र विशेषणस्य निर्माणम् अस्ति। अतः अस्य नाम धातुसाधित विशेषणम्। धातुः अस्ति, तस्य अग्रे प्रत्ययः अस्ति, तेन धातुसाधितं, धातुतः निर्मितं विशेषणं भवति। एतस्य अर्थः अपि भूतकालः अस्ति। एतस्य उपयोगः कर्तरिप्रयोगे अस्ति। अतः कर्तरि भूतकालवाचक
धातुसाधित विशेषणम् इति अस्य नाम। प्रत्ययः कः? तवतु प्रत्ययः। तवतु प्रत्ययः अस्ति, तत्र तवत् इति योजितं भवति। क्षम्यताम्। वाक्यं कथं भवति? अत्र विशेषणम् अस्ति, विशेषणस्य लिङ्गं वचनं विभक्तिः च विशेषानुसारम् अस्ति। अतः छात्रः पठितवान् पुल्लिङ्गे, बालिका पठितवती स्त्रीलिङ्गे, मित्रं पठितवत् नपुंसकलिङ्गे। एवं तवतु प्रत्ययानाम् उपयोगः प्रवेशपुस्तके सप्तमपाठे अस्ति। अधुना एतानि वाक्यानि कथं भवन्ति? बालकः पठितवान्, बालकौ पठितवन्तौ, बालकाः पठितवन्तः पुल्लिङ्गे, बालिका पठितवती, बालिके पठितवत्यौ, बालिकाः पठितवत्यः स्त्रीलिङ्गे, मित्रं पठितवत्, मित्रे पठितवती, मित्राणि पठितवन्ति नपुंसकलिङ्गे। एवं वाक्यानि भवन्ति। इदानीम् अत्र पुरुषभेदः नास्ति। यदि पुरुषः अस्ति सः वदति अहं पठितवान्, यदि महिला अस्ति सा वदति अहं पठितवती। एवं अत्र पुरुषभेदः नास्ति, अत्र लिङ्गभेदः अस्ति, यतः एतत् कृदन्तं विशेषणम् अस्ति। एवं क्रियापदस्य स्थाने कृदन्तस्य उपयोगः भवितुम् अर्हति। अर्थः समानः। बालकः अपठत्, बालकः पठितवान्, अर्थः समानः अस्ति। बालिका अपठत्, बालिका पठितवती, अर्थः समानः। मित्रम् अपठत्, मित्रं पठितवत्, समानं वाक्यम्। एवम् अर्थः समानः, केवलं रचना भिन्ना। अपठत् इति क्रियापदं लङ्लकारः, पठितवान् पठितवती इति तवतु प्रत्ययान्तं विशेषणं कृदन्तम्। एवम् अत्र परिवर्तनाभ्यासः अस्ति। बालकः सेवितवान्, बालकः असेवत इति लङ्लकारः क्रियापदम्। एवं परिवर्तनाभ्यासः अस्ति। इदानीं वाक्यत्रयं समानं। सः करोति स्म, स्म इति अव्ययं वर्तमानकालः। समानः अर्थः सः अकरोत् लङ्लकारः। समानः अर्थः सः कृतवान् कृदन्तप्रत्ययः तवतु प्रत्ययः। वाक्यत्रयमपि समानं, रचना भिन्ना, अर्थः समानः। एवं वाक्यानाम् अभ्यासं कुर्मः। एवं लङ्लकारः तवतु प्रत्ययः च एतेषां परिवर्तनम्। पुनः व्यवहारे अस्य धातुः अस्ति, तस्य उपयोगः आवश्यकः भवति। एवं वर्तमानकाले अपि आवश्यकः। अहम् अस्मि, अहम् अध्यक्षा अस्मि, एवं वाक्यानि सन्ति। पुनः भूतकाले अपि आवश्यकम्, अहं बालिका आसम्। एवम् अस्य धातुः महत्वपूर्णः अस्ति। तस्य रूपाणि प्रवेशपुस्तके सप्तमपाठे सन्ति। अनन्तरं प्रवेशपुस्तके अष्टमपाठे त्वाल्यप्रत्ययानाम् उपयोगं कृत्वा कृदन्त अव्ययानि कथं सन्ति। यत्र कर्ता समानः अस्ति, सः एकः एव कर्ता प्रथमम् एकं कार्यं करोति, अनन्तरं द्वितीयम्, अनन्तरं तृतीयम्, एवं बहूनि कार्याणि करोति, तर्हि एकस्मिन् वाक्ये वयं वक्तुं शक्नुमः बालकः क्रीडति, बालकः पठति। एवं वाक्यद्वयं न आवश्यकं, बालकः क्रीडित्वा पठति। एवं त्वा इति प्रत्ययस्य योजना भवति। यदा क्रियापदे तत्र उपसर्गः अस्ति तदा यक् प्रत्ययः भवति। बालकः प्रक्षालयति, बालकः पिबति, बालकः प्रक्षाल्य जलं पिबति। एवं
ल्यबन्तव्यम् त्वा तथा ल्यप् पूर्वतनक्रियां दर्शयति, अतः पूर्वकालवाचकं कृदन्तम् अव्ययम् अस्ति। यदा उपसर्गः अस्ति तदा ल्यप् भवति, यदा उपसर्गः नास्ति तदा त्वा भवति। एवं त्वा ल्यप् प्रत्ययानां योजना प्रवेशपुस्तके अष्टमपाठे दर्शिता, नवमपाठे तुमुन् प्रत्ययानां योजना दर्शिता। किमर्थम्? यत्र क्रिया अस्ति क्रियायाः कृते तदा पठितुम् इति तुम् प्रत्ययस्य योजना भवति। तुम् प्रत्ययस्य योजना हेतुं दर्शयति, कारणं दर्शयति, अतः हेत्वर्थकं तुमन्तं कृदन्तम्। एवं अहं पठितुं ग्रन्थालयं गच्छामि। अहं किमर्थं ग्रन्थालयं गच्छामि? पठितुम् इति हेतुं दर्शयति। एवं तुमुन् प्रत्ययस्य योजना नवमपाठे दर्शिता, क्रियापदस्य विभाजनम् अपि नवमपाठे दर्शितम् अस्ति। दशमपाठे दशलकाराणां परिचयः कारितः अस्ति। अत्र अस्माकं कृते अभ्यासार्थं प्रवेशपुस्तके लङ्लकारः भूतकाले, लट् लकारः वर्तमानकाले, लुट् लकारः भविष्यत्कालः, पुनः आज्ञार्थः लोट् लकारः इति केवलम् अत्र अस्माकं कृते अभ्यासार्थं सन्ति, किन्तु परिचयः अत्र कारितः अस्ति। पुनः दशमपाठे अत्र एकः नूतनः लुङ् इति लकारः दर्शितः अस्ति, यत्र भूतकाले भविष्यत्कालः इति एकः प्रकारः अत्र दर्शितः अस्ति। दशमपाठे अस्ति भूतकाळातील भविष्यकाळ एवं अत्र दशमपाठे दशलकाराः, दशलकाराणां परिचयः कारितः अस्ति दशमपाठे। तत्र दश गणाः सन्ति धातूनां, तस्यापि परिचयः कारितः अस्ति। अनन्तरं वयं स्वयं लकारतालिकां लेखितुं शक्नुमः। अस्माकं कृते पञ्च लकाराः अभ्यासार्थं सन्ति प्रवेशपुस्तके। वयं तेषां पञ्चलकाराणां तालिकां परस्मैपदिनः आत्मनेपदिनः च धातवः तेषां तालिकां लिखामः।